नमस्सर्वेभ्यः सुसायं च। अद्य साहित्ये काव्यलक्षणं पठामः। कविर्वर्णने इत्यस्मात् धातोः कवयति वर्णयति वा इति व्युत्पत्त्या लोकोत्तरवर्णनानिपुणः कविः इत्यर्थः अवगम्यते। अत्र केचित् कवयः शब्द एव काव्यम् इति कथयन्ति, अन्ये शब्दार्थौ काव्यम् इति स्वीकुर्वन्ति, अपरे च पदावली काव्यम् इति आमनन्ति। आचार्यदण्डिनः मते काव्यादर्शे शरीरं तावदिष्टार्थव्यवच्छिन्ना पदावली इति काव्यस्य लक्षणम्। काव्यदीपिकायां क्रान्तिचन्द्रस्य मते इष्टार्थव्यवच्छिन्ना पदावलीति काव्यम्। अग्निपुराणे इष्टार्थव्यवच्छिन्ना पदावली काव्यं स्फुरदलङ्कारं गुणदोषवर्जितम्। जयदेवः चन्द्रालोके निर्दोषालक्षणवती सरीतिर्गुणभूषिता सालङ्काररसानेकवृत्तिर्वा काव्यनाम भाक् इति काव्यलक्षणमुच्यते। विश्वनाथः साहित्यदर्पणे वाक्यं रसात्मकं काव्यम् इत्युच्यते। काव्यालङ्कारे भामहः शब्दार्थौ सहितौ काव्यम् इति वदति। काव्यालङ्कारसूत्रवृत्तौ वामनाचार्यः एवमुच्यते। काव्यशब्दोऽयं गुणालङ्कारसंस्कृतयोः शब्दार्थयोर्वर्तते। भक्त्या तु शब्दार्थवचनमात्रो अत्र गृह्यते इति। रुद्रटस्य काव्यालङ्कारे अपि शब्दार्थौ काव्यम् इत्येव वदति। कुन्दकस्य वक्रोक्तिजीविते काव्यलक्षणमेवमस्ति। शब्दार्थौ सहितौ वक्रकविव्यापारशालिनी बन्धे व्यवस्थितौ काव्यं तद्विदाह्लादकारिणी इति। आनन्दवर्धनः ध्वन्यालोके उच्यते। सहृदयहृदयाह्लादी शब्दार्थमयत्वमेव काव्यलक्षणम् इति। हेमचन्द्रः काव्यानुशासने वदति। अदोषौ सगुणौ सालङ्कारौ च शब्दार्थौ काव्यम् इति। मम्मटस्य काव्यप्रकाशे काव्यलक्षणम् एवमस्ति। तददोषौ शब्दार्थौ सगुणावनलङ्कृति पुनः क्वापि इति। जगन्नाथस्य रसगङ्गाधरे एवमस्ति। रमणीयार्थप्रतिपादकः शब्दः काव्यम्। काव्यमीमांसायां राजशेखरः एवम् उच्यते। शब्दार्थौ ते शरीरः इति। प्रथमवाग्भटस्य काव्यलक्षणमस्ति। गुणालङ्कारसहितौ शब्दार्थौ दोषवर्जितौ इति। द्वितीयवाग्भटाचार्यस्य काव्यलक्षणमस्ति। शब्दार्थौ निर्दोषौ सगुणौ प्रायः सालङ्कारौ काव्यम् इति। एवं प्रकारेण प्रचलितेषु विभिन्नमतेषु शब्दार्थौ काव्यम् इति विषयकानि मतानि एव श्रेष्ठानि भवन्ति। उच्यते यथा अर्थस्य व्यञ्जकत्वे तु शब्दस्य सहकारिता अर्थोऽपि व्यञ्जकस्तत्र सहकारितया मतः इति। मम्मटस्य काव्यलक्षणं विवृणोति। काव्यस्य किं लक्षणमिति जिज्ञासायामाह मम्मटाचार्यः। तददोषौ शब्दार्थौ सगुणावनलङ्कृति पुनः क्वापि इति। तत् शब्दस्य पूर्वपरामर्शकत्वात् काव्यम् इत्यर्थः। अनलङ्कृति पुनः क्वापि पदमिति
सालङ्कारः इत्यस्य ग्राहकम्। तेन दोष अभाव गुणालङ्कारादिविशिष्टौ शब्दार्थौ काव्यम् इति। दोषत्वं नाम उद्देश्यप्रतीतिबन्धकत्वम्। काव्यसौष्ठवप्रतिपादने च्युतसंस्कारप्रभृतयः नित्याः दोषाः काव्यहानिकारकाः। अपरं तु माधुर्यौजप्रसादगुणत्रयसमन्वितं शब्दार्थयुगलं काव्यम्। आस्वादव्यञ्जकस्य शब्दे अर्थे च सत्वात् शब्दार्थयुगलस्य काव्यत्वं सुखदम्। अनलङ्कृति इत्यत्र नञः ईषदर्थकतया सर्वत्र सालङ्कारौ क्वचित्तु स्फुट अलङ्कारविरहेऽपि न काव्यत्वहानिः इति मम्मटमतं काव्यलक्षणम्। यथा यः कौमारहर इति उदाहरणं वर्तते। तत्र रसयुक्तस्थलेषु स्फुटालङ्कारविरहेऽपि न काव्यत्वापत्तिः। अतः दोषरहितौ गुणसहितौ अलङ्कारमण्डितौ शब्दार्थौ क्वचित्तु अलङ्काररहितौ शब्दार्थौ वा काव्यम् इति काव्यलक्षणम्। विश्वनाथसम्मतं काव्यलक्षणं प्रतिपादयति। मम्मटादीनां प्राचीन आचार्याणां शब्दार्थयुगलस्य काव्यलक्षणम् आक्षिपता आचार्य विश्वनाथेन प्रशस्तं काव्यलक्षणं प्रतिपादितम् इत्थं यत् वाक्यं रसात्मकं काव्यम्। आचार्येण रस एव काव्यस्य आत्मा इति प्रतिपाद्य तद्विना काव्यस्य काव्यत्वं न अङ्गीकृतम्। रसाभावे शब्दार्थमयं वाक्यं वाक्यमेव। लक्षणे अस्मिन् विशेषणद्वयं वर्तते। तत्र किं वाक्यमिति जिज्ञासायामाह। वाक्यं स्यात् योग्यता आकाङ्क्षा आसक्तियुक्तं वाक्यम्। रसात्मकः इत्युच्यते रस एव आत्मा साररूपतया जीवनाधायकः यस्य इत्यर्थः। शृङ्गारादिनवरसेषु कोऽपि रसः अङ्गीत्वेन जीवनाधायकत्वेन वा तिष्ठति तदा तत् वाक्यं काव्यताम् उपैति। रसाभासादिस्थले अव्याप्तिवारणाय रस्यते इति रसः इति व्युत्पत्त्या भावतदाभासादयोऽपि गृह्यन्ते। अतः न हि रसादृते कश्चिदर्थः प्रवर्तते इति नयेन नवीनम् उत्कृष्टं च लक्षणम् आचार्यसम्मतं दिगिति। जगन्नाथदिशा काव्यलक्षणं विवृणोति। मम्मटादीनां प्राचीनाचार्याणां शब्दार्थयुगलस्य काव्यलक्षणमाक्षिपता पण्डितराजजगन्नाथेन काव्यशब्दस्यैव काव्यत्वं स्वीकृत्य प्रोक्तं रमणीयार्थप्रतिपादकः शब्दः काव्यम्। लक्षणे अस्मिन् अनुरागादिरूपरमणीयार्थप्रतिपादके कामिनी कटाक्षादौ अतिव्याप्तिवारणाय शब्द इति विशेषणपदम्। खडानयनादि अर्थप्रतिपादके खडमानय इत्यादि वाक्ये अधिव्याप्तिवारणाय रमणीयेति। रमणीयशब्दप्रतिपादके पुत्रस्ते जातः इत्यादौ अधिव्याप्तिवारणाय अर्थेति। रमणीयतायाः लोकवैचित्र्या व्यवस्थितिम् आधातुम् आह रमणीयता च लोकोत्तराह्लादजनकज्ञानगोचरता इति।
अतः यदर्थविषयकज्ञानेन अलौकिकः आनन्दः जायते तस्य ज्ञानस्य विषयभूतः अर्थे रमणीयः इति रमणीयतायाः व्यवस्थितेः। अतः चमत्कारजनक भावना विषय अर्थप्रतिपादकशब्दत्वं काव्यत्वम् इति जगन्नाथमतम्। इत्थं रमणीयार्थप्रतिपादकत्वे सति काव्यत्वमिति फलितम्। आचार्यकुन्तकमतानुसारं काव्यलक्षणमेवमस्ति। वक्रोक्तिरेव वैदग्ध्यभङ्गी फणितिरुच्यते। विभावैः ललनोद्यानादिभिः आलम्बनोद्दीपनकारणैः रत्यादिकः भावः जनितः। विभावैः सह स्थायिभावानाम् उत्पाद्य उत्पादकभावः, अनुभावैः सह गम्यगमकसम्बन्धः, व्यभिचारैः सह पोष्यपोषकभावः, शङ्कुत अनुमिति श्रीशङ्कुकस्य अनुमिति चित्रदुरगन्यायेन सामाजिकेषु विद्यमानया वासनया अनुमितिसाहाय्येन रसानुभूतिः। अत्र सम्यक् मिथ्यासंशयप्रतीतिभ्यः विलक्षणया चित्रदुरगन्यायेन रामोऽयमिति प्रतिपत्या रसानुभूतिः। अत्र हि दोषः नानुभूतिमूला स्वानुमितिमूला अनुमाने बुद्धेः विषयः न अनुभूतेः। अत्र संयोगात् गम्यगमकभावः रामेव अयमवयवे रामः सेयं ममाङ्गेषु सुधारसखडा लोचनगोचरं गतः इति। एवं काव्यलक्षणं पुनरेकवारं वदामि। अग्निपुराणे संक्षेपात् वाक्यमिष्टार्थव्यवच्छिन्ना पदावली काव्यम्। भामहस्य काव्यालङ्कारे शब्दार्थौ सहितौ काव्यम्। राजशेखरस्य काव्यमीमांसायां शब्दार्थयोः यथावत् सहभावेन विद्या साहित्यविद्या। पुनः महिमभट्टस्य व्यक्तिविवेके वाच्यस्तदनुमितो वा यत्रार्थः अर्थान्तरं प्रकाशयति सम्बन्धतः कुतश्चित् सा काव्यानुमितिरित्युक्ता इति। क्षेमेन्द्रस्य औचित्यविचारचर्चायाम् अलङ्कारस्त्वलङ्कारा गुणा एव गुणा सदा औचित्यं रससिद्धस्य स्थिरं काव्यस्य जीवितम् इति। पुनः वामनस्य काव्यालङ्कारसूत्रवृत्तौ काव्यशब्दोऽयं गुणालङ्कारसंस्कृतयोः शब्दार्थयोर्वर्तते इति। रुद्ररथस्य काव्यालङ्कारे शब्दार्थौ काव्यम् इति। ध्वन्यालोकस्य आनन्दवर्धनाचार्यस्य ध्वन्यालोके शब्दार्थशरीरं तावत् काव्यम् इति। हेमचन्द्रस्य काव्यानुशासने अदोषौ सगुणौ सालङ्कारौ च शब्दार्थौ काव्यम् इति। वाग्भटाचार्यस्य वाग्भटालङ्कारे शब्दार्थौ निर्दोषौ सगुणौ प्रायः सालङ्कारौ च काव्यम् इति। विद्यानाथस्य प्रतापरुद्रयशोभूषणे गुणालङ्कारसहितौ शब्दार्थौ दोषवर्जितौ काव्यम् इति। विद्याधरस्य एकावल्यां शब्दार्थौ वपुरस्य तत्र विबुधैरात्माभ्यधायि ध्वनिः इति। शोधोधनो रसादिमत् वाक्यं काव्यम् इति। जयदेवस्य चन्द्रालोके निर्दोषा लक्षणवती सरीतिर्गुणभूषिता सालङ्काररसानेकवृत्तिर्वा काव्यनामभाक् इति काव्यलक्षणम् उच्यते।
काव्यप्रकाशटीकायां माणिक्यचन्द्रस्य सङ्केतनाम काव्यप्रकाशटीकायां काव्यलक्षणमेवमस्ति। काव्यं रसादिमद्वाक्यं श्रुतं सुखविशेषकृत् इति। एवं काव्यलक्षणानि अपि समाप्तानि। धन्यवादः।